कमलाकुचोचुककुङ्कुमतो नियतारुणितातुलनीलतनो। कमलायतलोचनलोकपते विजयी भववेङ्कटशैलपते सच्युतिर्मुख षण्मुख पञ्चमुख प्रमुखा किल दैवतमौलिमणे शरणागतवत्सलशौर्यनिधे परिपालय मामृषशैलपते अतिवेललया तव दुर्विषहैरनुवेलकृतैरपरा दशतै त्वरितं मृषशैलपते परया कृपया परिपायि हर I hey. अधिवेङ्कटशैलमुदारमतेर्जनताभिमतादिकदा नरतात् परदेवतया गदिनान्निगमयि कमलादयितान्न परं कलये कलवेणुरवावशगोपवधो शतकोटिभृता स्मरकोटिसमात् प्रतिवल्लभिकाभिमिकात् सुखदा त्वसुदेवसुतान्न परं कलये अभिराम गुणाकर दा शरथे जगदे कधनुर्धर धीरमते रघुनायक राम रमेश विभो वरधो दया अवनीतनयाकमनीयकरं कमनीयकरं रजनीकरचारुमुकाम्बुरुहं रजनीचरराजतमोमिहिरं महनीयमहं रघुराममये सुमुखं सुहृतं सुलभं सुकृतं स्वनुजं च सुखाय ममोगशरं अपहाय रघुद्वह मन्यमहं न भजे विना वेंकटेशं ननाथो तो ननाथ सदा वेंकटेश स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ अहं धूरुतस्ते पदाम्बोजयुग्मप्रणां मे च यागत्य सेवां करोमि सकृत्सेवया नित्यसेवाफलं कं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश शेष अग्ना मैया दोषा न शेषा हरे क्षम सत्म क्षम सत्म शेषशैलशि कामणे